श्रीमद्भागवत महापुराणं पंचमस्कंदः अथ सप्तमोऽध्यायः ऐन्दावद् स्कंदं एळावद् अध्यायं भरतचरितम्। शुक उवाच भरतस्तु महाभागवतः यदा भगवतौ अवनितलपरिपालनाय संचिन्तितः धनुशासनपरः पञ्चजनीं विश्वरूपदुहितरम् उपयेम्ये तस्यामुहवा आत्मजान् कात्स्येन अनुरूपान् आत्मनः पञ्चजनयामास भूतादिरिव भूतसूक्ष्मानि सुमतिं राष्ट्रभृतं सुदर्शनम् आवरणं धूम्रकेतुमिति अजनामं नामैतद्वर्षं भारतमिति यत आरभ्य व्यपदिशन्ति स बहुविन्महीपतिः पितृपितामहवद् गुरुवत्सलतया स्वे स्वे कर्मणि वर्तमानाः प्रजाः स्वधर्मम् अनुवर्तमानः पर्यपालयत्। ईजे च भगवन्तं यज्ञक्रतुरूपं क्रतुभिः उच्चावचैः श्रद्धया आहृताग्निहोत्र दर्शपूर्णमासचातुर्मास्य पशुसोमानां प्रकृतिविकृतिभिः अनुसवनं चातुर्होत्र विधिना सम्प्रचरत्सु नानायागेषु विरचिताङ्गक्रियेष्व पूर्वं यत्तत्क्रियाफलं धर्माख्यं परे ब्रह्मणि यज्ञपुरुषे सर्वदेवतालिङ्गानां मन्त्राणाम् अर्थनियामकतया साक्षात्कर्तरि परदेवतायां भगवति वासुदेव एव भावयमानः आत्मनैपुण्यं हृदितकाषायो हविष्वद्वर्युभिः गृह्यमानेषु स यजमानः यज्ञभाजः देवांस्तान् पुरुषावयवेषु अभ्यत्यादयत् एवं कर्म विशुद्ध्या विशुद्ध सत्त्वस्यान्तर्हृदयाकाशशरीरे ब्रह्मणि भगवति वासुदेवे महापुरुषरूपोपलक्षणे श्रीवत्स कौस्तुभवनमालारिधरगदादिभिः उपलक्षिते निजपुरुषहृल्लिखितेनात्मनि पुरुषरूपेण विरोचमान उच्चैस्तरां भक्तिः अनुदिनमेदमानरया जायत। एवं वर्षायुतसहस्रपर्यन्त अवसितकर्मनिर्वाण अवसरोऽधिभुज्यमानं स्वतनयेभ्यो रिक्तं पितृपैतामहं यथादायं विभज्य स्वयं सकलसम्पन्निकेतात् स्वनिकेतात् पुलकाश्रमं प्रव्राज्य यत्र वाव भगवान् हरिरत्यापि तत्रत्यानां निजजनानां वात्सल्येन सन्निधाप्यत इच्छारूपेण यत्राश्रमपदान्युभदयो नाभिः भैर्दृशचक्रैः चक्रनदी नाम सरित्प्रवरा सर्वतः पवित्रीकरोति तस्मिन् भाव किल सकल एकलः पुलहाश्रमोपवने विविधकुसुमकिसलय तुलसिकाम्बुभिः कन्दमूलफलोपहारैश्च समीहमानः भगवत आराधनं विविक्त उपरतविषयाभिलाष उपभृतोपशमः परां निर्वृतिम् अवाप।
तयेतम् अविरतपुरुषपरिचर्यया भगवती प्रवर्धमान अनुरागभरधृतहृदयैशैथिल्यः प्रहर्षवेगेनात्मन्युद्भिद्यमान रोमपुलककुलक औत्कण्ठ्यप्रवृत्तप्रणयबाष्प निरुद्धावलोकनयन एवं निजरमणारुण चरणारविन्दानुध्यानपरिचित भक्तियोगेन परिप्लुतपरमाह्लादगम्भीर हृदयहृदावकाडदिशनस्तामपि क्रियमाणां भगवत्सपर्यां न सस्मार इत्थं धृतभगवद्व्रतजनेयाजिन वासस अनुसवनाभिषेकार्द्रकपिशकुटिल जडाकलापेन च विरोचमानः सूर्यर्चा भगवन्तं हिरण्मयं पुरुषमुज्जिहाने सूर्यमण्डलेभ्युपतिष्ठन् एतद् उहोवाच पररोजःसवितुर्जातवेदो देवस्य भर्गो मनसेदं जजान सुरेदसादः पुनराविश्य चष्टे हंसं कृद्रानं नृषतृङ्गिरामिमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भरतचरिते भगवत्परिचर्यायां सप्तमोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।